आचार्य द्वितीय खंड साहित्य विभागे अद्य वयं नेषद्महाकाव्यस्य परिचयरूपेण संस्कृतकाव्यस्य उद्भव एवं विकासश्च इति विषये चर्चां कुर्मः। संस्कृतभाषा सर्वेषां भाषाणां श्रेष्ठभाषा सम्पन्ना प्राचीनतमा। अस्य वाङ्मये अद्वितीयं वैशिष्ट्यं साम्प्रतमपि महत्वपूर्णं स्थानं वर्तते। भारतीय संस्कृते अनुप्राणित सुरभारती मंदाकिनी पीयूषधारा अवगाहनेन हृदये परम विश्रांतिं प्राप्नोति। तदनन्तरं युगान्तरेषु प्रवाहिताः भारतीय चिन्तनधारा अक्षुण्णधारा यत्र नैकानेक संक्रमण व्युत्क्रमणां पारं कृत्वा अद्यावधि निरंतर अजस्ररूपेण प्रवहमाना भवति। भारते भारतीयतायाः स्नेहेन सुधीजनाः सम्मानदृष्ट्या अस्य सम्मानं कुर्वन्ति। अतः भारतीय संस्कृति धर्म दर्शन इत्यादीनां तत्वानाम् अनुशीलनम् अत्र प्राप्यते। समस्त मौलिक निधि संस्कृत भाषायाम् एव साहित्ये एव वर्तते। अत्र भारतीय दर्शनं धर्मशास्त्रं विधिशास्त्रम् अर्थशास्त्रं कामशास्त्रं स्थापत्यं गणित फलित ज्योतिष आयुर्वेद विज्ञान मंत्र तंत्र यंत्र संगीत शास्त्रादीनां समाज शास्त्र इतिहास पुराण काव्यशास्त्र नाट्यशास्त्र इत्यादीनां कलादीनां च अध्ययनं प्राप्यते। अनेनैव भारतस्य मौलिकस्वरूपं संस्कृतिज्ञानम् अत्र प्राप्यते। अतः अस्य उद्भवस्य स्वरूपं कथम् इति जिज्ञासा वर्तते। निश्चयपूर्वकं कथितुं न शक्यते, यतोहि कदा अस्य काव्यधारायाः प्रस्फुटनम् अभवत् तथा कथम् इति प्रामाणिक तथ्यानाम् अभावेन अंतिमो निर्णयः तु दुष्करः। तथापि काव्यधारायाः सृष्टि सहस्राब्द्या पूर्वम् अभूत् इति नवीनरूपेण नूतनस्वरूपेण अधुनापि साम्प्रतं प्रचलति निस्सरति। अतएव सामान्यरूपेण कथितुं शक्यते यत् मानवीय भावनानां प्रतिनिधित्वरूपेण काव्यसृष्टि मानवजाति सृष्ट्या सह प्रादुर्भूता। यतोहि मानवीय भावनानां प्राधान्यम् अनेनैव काव्यस्य हृदय संवेद्ये सहृदयालात्मकता इति उच्यते। मानव मानसे सहसा सुख दुख क्रोध करुणा भय विभ्रम विलास इत्यादीनां मार्मिक अनुभूति सहसैव भवति। अतः एतादृशानां भावानां भावसंपृक्त मानसरूपेण आनन्दमग्नाः यदा भवन्ति जनाः तदैव एतादृशा मनोभावाः बहिर्निर्गताः निस्सरिताः काव्यधारारूपेण एव प्रस्फुटिताः भवन्ति। लौकिक संस्कृत काव्यस्य प्रादुर्भावः कथम अभूत् इति लौकिक आदिकाव्य रामायणे प्रणयनं भावात्मक रूपेण एव अस्ति। यतोहि वाल्मीकि यदा माध्यन्दिन स्थाने स्नानार्थं तमसा नद्या तटे गतवान् तदनन्तरं व्याधं दृष्ट्वा क्रौञ्चयुगलेन एकः क्रौञ्च पक्षीवधः तेन कृतः। अतः विलपन्ति तस्य युगलस्य सहसा पाणिनि मनसि भावः संजातः। मा निषाद प्रतिष्ठां त्वं गमः शाश्वती समा यत् क्रौञ्च मिथुनादेकम् अवधि काम मोहितम्। अर्थात अरे निषाद, तू अधिक समय तक प्रतिष्ठा को प्राप्त नहीं करेगा, क्योंकि तूने क्रौञ्च युगल में से एक को काम मोहित को मार करके अच्छा नहीं किया। वस्तुतः वाल्मीकि महर्षि मानसोद्गार
यत् शोकाकुल हृदयस्य सहसैव निःसृता। अतः वाल्मीकि शोक एव कवि, यस्य हृदयस्य स्पर्शं किंचित वक्तुम् अनेनैव रागात्मिका वृत्ति एव काव्य व्यापारे प्रवृत्त भवति। अतः अनिर्वचनीय शोक एव काव्यस्वरूपेण बहिर्प्रस्फुटितः भवति। कथितं च सो अनुव्यवहारणाद् भूय शोकः श्लोकत्वमागतः। शोक एव श्लोकरूपेण बहिर्निस्सरितः। तदनन्तरं चिंतनं करोति कवि, पाशबद्धोऽक्षरसमः तंत्रीलय समन्वितः शोकार्थस्य प्रवृत्तो में श्लोको भवतु नान्यथा। अर्थात सर्वे भावाः आनंदमयः कथम इति आशंका। यतो हि सुखस्य भावः दुःखस्य निर्वेदस्य ग्लाने, किंतु सर्वत्र आनंदं प्रसरति इति शंका वर्तते। किंतु करुणादिरसेषु दुःखमयत्वेपि आनंदं कथं प्राप्नोति इति समाधानम् आचार्य विश्वनाथेन कृतं। कथं? करुणादावपि रसे जायते यत् परमं सुखं स चेतसाम् अनुभव प्रमाणं तत्र केवलम्। तत्र केवलं सहृदयानां हृदय एव प्रमाणम्, अन्य प्रमाणस्य आवश्यकता नास्ति। अतः करुणा अपि सुखकरी। यतो हि नाट्यादीनां करुणरसे वर्तते, तथापि निरन्तरम् अवलोकयन्ति जनाः, तत्र आनन्दं प्राप्नुवन्ति, अनेनैव तत्र गच्छन्ति। काव्यरसस्य अनुभूति केवलं सहृदयानां हृदये एव भवति। अन्यथा तु रंगमंचे यथा काष्ठादयः कुड्म्यादयः अस्मयः प्रस्तरखण्डा अपि वर्तन्ते, किन्तु तेषाम् अनुभवं रसस्य आस्वादनं कर्तुं न शक्नुवन्ति ते। अतः कथितं सवासनानां सभ्यानां रसस्यास्वादनं भवेत् निर्वासनास्तु रंगान्तः काष्ठकुड्यास्म सन्निभा। वासना से युक्त सहृदय रसिकों को ही रस का आस्वादन कराता है। अगर ऐसा नहीं होता तो वासना से रहित पुरुष किस तरह से है? जैसे नाट्यशाला में काष्ठ, दीवार, प्रस्तरखंडा इत्यादि जड़वत् ते पतन्ति स्थिरा भवन्ति न अनुभवन्ति रसादीनाम् आनंदम। अतः भारतीय विचारधारा काव्यम आनंद स्वरूपम कथयन्ति। आनंद स्वरूप कारणेनैव रसम ब्रह्म सदृशम ज्ञायते। अतः वेदांत दर्शनकाराः तु सच्चिदानंद इति उच्यन्ते। अनेनैव आनंद प्राप्त्यार्थम काव्यस्य विकासः अभवत्। प्रसिद्ध काव्यालोचकः मम्मटः अपि कथयति आह्लादैकमयी नवरसरुचिरा, आह्लादैकमयी नवरसरुचिरा भारती जयति। अनेन प्रकारेण काव्यसृष्ट्या भावना महत्वपूर्ण स्थानं तत्र वर्तते। मानवस्य सुख दुःखात्मक अनुभूति कविता रूपेणैव बहिरागच्छति। तत्र मानव जीवनेन सह कवितायाः प्रगाढ़ संबंधः वर्तते। अतः विकासस्य मानवजाते विकासस्य कविता विकासः सम्यक् रूपेण प्रचलति। साहित्यस्य विकासक्रमे विभाजनकालः कर्तुं शक्यते। यत् वैदिककालः, वेदोत्तरकालः, आर्षमध्यकालः वा, महाभारतकाल, पुराणकालः वा, कालिदासात् पूर्वकालः,
कालिदासोत्तर काल है। सर्वप्रथम वैदिक काले वेदानां सृष्टि महत्वपूर्णा। संस्कृत साहित्ये वैदिक साहित्यस्य विषये निश्चयपूर्वकं कथितुं न शक्यते यत् साहित्यस्य निर्माणं कदा प्रारम्भम् अभूत्। तत्र विद्वांसः ऐक्यरूपेण कथितुं न शक्नुवन्ति। अतः सर्वप्रथमं प्रारंभिक कालः संहिता साहित्यरूपेण स्वीकुर्वन्ति। ऋग्वेद संहिता सर्वाधिक प्राचीना इति सर्वे स्वीकुर्वन्ति। समस्त शास्त्रेषु उद्भवस्थानं वेदे एव प्राप्यते। भारतीय मनीषिणाम् अवधारणा अस्ति यत् काव्यस्य उद्भव वेदेभ्यः। वैदिक साहित्ये उच्चकोटिकाव्यशास्त्रीय विधानां दर्शनं प्राप्यते। अनेनैव तत्र गुसावर्णने सरसत्वं, स्वाभाविकत्वं, माधुर्यं, रमणीयत्वं, कमनीयत्वं प्राप्यते। सहसैव हृदयम् आकर्षति। वैदिक ऋचासु नैसर्गिक रागात्मिक कमनीय सहज वृत्ति पाठकानां चित्ते सहसैव बलात् चित्ते स्थिरा आगच्छति वा मनसि। अनेनैव अत्र एकस्मिन् उदाहरणे सूर्यो देवी मुससं रोचमाना मर्त्योनयोषाम् अभ्येति पश्चात् यथा सूर्ये तथैव अनुगमनं करोति उषायाः। यथा एकः पुरुषः नार्या पृष्ठे पृष्ठे चलति तथैव सूर्यः उषायाः पृष्ठे पृष्ठे अनुगमनं करोति इति वेदे उदाहरणं प्राप्यते। देवी उषायाः साम्यं सुन्दरनर्तक्या वा एतादृशी वर्तते यथा प्रियजने या प्रियजनार्थं स्ववक्षस्थलं प्रदर्शयति एका कुमारी, तथैव उषा स्वसौन्दर्यं स्वरूपं प्रदर्शयति सूर्यं भास्करं वा। अनेनैव रसमयी उक्तीनां दर्शनं भवति। अतः वैदिक साहित्यस्य समन्वये काव्यशास्त्रीय अनेक तत्त्वानां तत्र प्राप्यते। अनेनैव कथितुं शक्यते यत् साहित्यस्य चत्वारि अंगानि संहिता, ब्राह्मण, आरण्यक, उपनिषद। वैदिक धारा अविच्छिन्न रूपेण प्रवाहिता। अनेनैव वेदोत्तरकाले आर्षकाल इति उच्यते। ग्रंथरत्न रामायणस्य तदा निर्माणम् अभवत्। महर्षि वाल्मीकि आदिकवि सर्वे मन्यन्ते। लौकिक संस्कृत काव्यस्य आद्य ग्रंथ परवर्ती उपजीव्य ग्रंथरूपेण काव्यरसानाम् उल्लेखः तत्र प्राप्यते। रसै श्रृंगार करुण हास्य रौद्र भयानकै वीराधिवी रसै युक्तै। अनेन प्रकारेण अस्य ग्रंथस्य आधारेण लक्षणग्रंथकाराणां काव्यलक्षणादीनां विषयाणां प्रतिपादनं कृतम्। करुणरसस्तु अस्य काव्यस्य बीजं। काव्यस्य जन्मम् एव करुणरसस्य वातावरणे अभवत्। महाकवि कालिदासेन रघुवंशे भवभूतिना उत्तररामचरिते आनंदवर्धनाचार्येण ध्वन्यालोके अस्य विषयस्य उल्लेखः कृतः। अनेनैव विकसितकाव्यशैल्या दर्शनं रामायणे प्राप्यते। काव्यस्य दृष्टि उत्तमकाव्यं रूपेण कथानककरुणार्णवं निमज्जितं। रामायणस्य भाषा सरस प्रवाहरूपेण च प्राप्यते।
कवि भाषा सुंदरी रसविलास रूपेण भावुक सहृदयम आकृष्टम विना नैव निवसति। अनेनैव तत्र ऋतूनां पर्वतादीनां नदीनां संध्या रजनी इत्यादीनां वर्णनम अतीवम अत्यंतं सजीव रूपेण हृदयाकर्षक रूपेण तत्र प्राप्यते। विविध प्रकाराणां छंदानां छंदो विषयक ज्ञानं परिपूर्णता वा तत्र प्राप्यते। अलंकाराणाम् अपि तत्र सम्यक् प्रयोगम लक्षण ग्रंथकारा अपि अस्मिन् महाकाव्ये अनेकानि उदाहरणानि स्वस्वलक्षणग्रन्थेषु आधारीकृत्य उदाहरणरूपेण तत्र प्रस्तुवन्ति। यथा ध्वन्यालोके एकः श्लोकः रवि संक्रांत सौभाग्ये तुषारावृत मंडल है निवासांद इवादर्श चंद्रमा न प्रकाशते। अत्र काव्यशैली मनोरमा गंभीरा च वर्तते। अनेनैव महाभारत कालः पुराण कालः वा रामायण ग्रंथस्य पश्चातवर्ती महाभारत काल है। तत्र पुराणानां प्रणयनपि अभवत्, अतएव पुराण काल से संज्ञा अपि अभिहिता। तत्र महाभारतस्य निर्माणं सर्वत्र प्रसिद्धं वर्तते। अस्य ग्रंथस्य निर्माणेन पर्याप्त सामग्री प्राप्ता साहित्ये शास्त्रे। काव्यरत्नेषु नैक महाकाव्यानां नाटकानां गीतिकाव्यानां कथानकं तत्र प्राप्यते। अनेनैव नैकानां श्लोकानाम् उदाहरणरूपेण तत्र प्राप्यते। यथा एकः प्रसिद्धः श्लोकः कर्णविप्रलम्भस्य अयं स रसनोत्कर्षी पीनस्तन विमर्दनः नाभ्युर्जघनस्पर्शी निविविसृंसनः करः। युद्ध क्षेत्रे यदा एका नायिका पत्युर्शवं दृष्ट्वा स्वशृङ्गार स्वरूपस्य तत्कालस्य वर्णनं चिन्तयति, कथयति च अयं सैव करः विसृंसनः अद्य मृतः। ये श्रृंगारिक क्रियाणां संचालनं कुर्वन्ति तदा अद्य कर्णरूपेण अत्र रणक्षेत्रे नाशं भूत्वा पतति। अनेन प्रकारेण नैकानां काव्यानाम् उदाहरणानि तत्र प्राप्यते महाभारते। अनेनैव शृङ्गाररसस्य रसधारा प्रवाहिता। यथा एकस्मिन् उदाहरणे पादन्यासैर्भुजविद्युतिभिः सस्मितैर्भ्रुविलासैः भज्यमध्यैश्चलकुचपटैः कुण्डलैर्गण्डलोलैः स्विद्यन्मुखे कबररसनाग्रन्थयः कृष्णवध्वो गायन्त्यस्था तडित इव ता मेघचक्रे विरेजु। शृङ्गाररसस्य सरसधारा अत्र प्रवाहिता। अनेनैव भक्तिभावनापूर्ण परिपूर्ण श्लोकस्य दर्शनम् अत्र भवति। केतुस्त्रिविक्रमयुतस्त्रिपतत्पताको यस्ते भयामय करो असुरदेवचम्बो स्वर्गाय साधुषु खले स्वितराय भूमन् पादय पुनातु भगवान भजतामघम नः।
अग्निपुराणे तु लक्षणग्रन्थानां स्वरूपं प्राप्यते। अत्र काव्यशास्त्रीयरहस्यानाम् उद्घाटनं तत् कृतं। काव्यस्य विश्लेषणरूपेण अत्र कथितं। संक्षेपाद् काव्यमिष्टार्थव्यवच्छिन्ना पदावली काव्यं स्फुरदलङ्कार गुणवद्दोषवर्जितम्। एतादृशी पदावली काव्यम् इति कथितं या दोषरहिता अलंकार गुणोपेता। कालिदासात् पूर्व काल है। रामायण पुराण कालोत्तर रूपेण कालिदासस्य पूर्व काल संस्कृत काव्ये अंधकारमय है। महाकवि कालिदासस्य कृतीनां साहित्यिक दृष्ट्या पर्याप्तं विकासं प्राप्यते। तत्र काव्यशास्त्रीय समस्त गुणाः प्राप्नुवन्ति। कवि काव्यव्यंजना विलासपूर्ण स्वरूपं तत्र ग्रंथेषु स्वग्रंथेषु प्रस्फुटनं कृतं तेन। अतः कालिदासस्य रचनासु छन्दानाम् अलङ्काराणां चातुर्यं प्राप्यते। कमनीयकलेवरं तत्र वर्तते। अनेनैव तस्य उत्कृष्टतम शैल्या अनुशीलनं स्पष्टम् अभवत्। पुराणकाले कालिदासात् पूर्वं निश्चितरूपेण महाकाव्यानां रचना तु अभवत्, किन्तु साम्प्रतं नोपलब्धा। अतः महर्षि पाणिनि कृत जाम्बवती विजयं काव्यं यद्यपि नामोल्लेखनं कदाचित् भवति, किन्तु अप्राप्तम्। अन्येनैव सदुक्तिकर्णामृतम् इति ग्रंथे कवि प्रशंसारूपेण एकस्मिन् पद्ये सुबन्धु कालिदास भारवी भवभूति दाक्षीपुत्र इत्यादीनाम् उल्लेखः प्राप्यते। पतंजलि पाणिनि आचार्यं दाक्षीपुत्र रूपेण संबोधयति। अनेनैव सरससुंदर रचना पाणिनि एका प्राप्ता। यथा गते अर्धरात्रं परिमन्दमन्दं गर्जन्ति यत्प्रावृषिकालमेघा अपश्यति वत्समिवेन्दुबिम्ब तच्छर्वरी गौरिव हुंकरोति। अनेनैव स्पष्टं महाभाष्ये यत् वररुचि महर्षिणापि एकं काव्यं लिखितं। छंद पिंगल आचार्येण छन्दशास्त्रे छन्दसूत्र इति ग्रंथः लिखितः। अनेनैव संस्कृतसाहित्यस्य विकासः अभवत्। एतादृशानां तथ्यानां ज्ञानं यत् भवति, महाकवि कालिदासस्य पूर्वं काव्यकलायाः अत्यधिक समुन्नति अभवत्, किन्तु कालवशात् विस्मृतं साम्प्रतं नष्ट प्राप्तं न प्राप्नुवन्ति। वयं ग्रंथानां प्राप्ति न वर्तमानसमये। अनेनैव शिलालेखेषु अपि तस्य विकासः जायते अवलोक्यते। रुद्रदामन गिरनारस्य शिलालेखः, हरिशेन लिखित समुद्रगुप्त प्रशस्ति अद्वितीय महत्वपूर्ण स्थानं, वत्सभट्टिनः अलंकृत काव्यशैल्याः प्रतिनिधिकविरूपेण स्थानं प्राप्यते। गोडीरीते प्रयोगं तत्र प्राप्यते। अत्र एकः पद्यः उदाहरणरूपेण चलत्पताकान्यबलासनाथान्यर्थशुक्लान्यधिकोन्नतानि
तडिल्लता चित्रसिताभ्रकूटतुल्योपमाना निगृहाणि यत्र। अस्य श्लोकस्य साम्यं कालिदासकृतमेघदूतस्य अस्मिन् श्लोके दृश्यते। विद्यत्वन्तं सलिलवनिता सेन्द्रचापं सचित्रा संगीताय प्रहतमुर्जा स्निग्धगम्भीरघोषम् अन्तस्तोयं मणिमयभुवस्तुङ्गं मभ्रं लिहाग्रा प्रासादत्वां तुलयितुं मलं यत्र तैस्तैर्विशेषैः। अनेन प्रकारेण कालिदासात् पूर्वं पूर्ववर्ती कवीनाम् उल्लेख है यत्र तत्र प्राप्यते। कालिदासोत्तर काल है। संस्कृत काव्ये सरलत्वेन सहज रमणीय सुकुमार शैल्याः चरमोत्कर्षः कालिदासस्य काव्यकलायां प्राप्यते। राजबली पांडे महोदयेन, प्रोफेसर जी.सी. झाला महोदयेन, प्रोफेसर चंडोपाध्याय इत्यादि विद्वांसः कथयन्ति यत् कालिदासस्य समयः ईसापूर्वं प्रथमशती मन्यन्ते सर्वे। कालिदासस्य संस्कृतसाहित्यं सर्वश्रेष्ठम् अद्वितीयम् अनुपमं च ज्ञायते। अतः कविता कामिन्या विलासः तत्र प्राप्यते। पाश्चात्य विद्वांसः अपि कालिदासस्य भूरि भूरि प्रशंसा कुर्वन्ति। तस्य काव्यसौष्ठवं, नाट्यकलायाः लालित्यं, गीतिकाव्यस्य सरसत्वं सर्वथा श्लाघ्यः इति उच्यन्ते पाश्चात्य विद्वांसः। शकुन्तलायाः तत्र कविता सुंदरी रूपेण अपर कविना संप्रक्त न सति अनाघ्रात प्रसून अलून किसलय अनाविद रत्न अनास्वादित नवीन मधुर रस सदृश या सुकृतेन प्राप्तः इति शाकुंतल वर्णने कविना कथितम्। अतः कालिदासः राष्ट्रीय कवि इति हजारी प्रसाद द्विवेदी महोदयेन उक्तम्। अनेन प्रकारेण काव्यत्रिवेणी प्रसाद माधुर्य वैदर्भी रूपेण, ध्वन्यात्मकता इति सरसकला रूपेण चमत्कारं तत्र प्राप्यते। कालिदासस्य काव्यशैली मनोरमा वर्तते। यथा शाकुन्तलवर्णने अनाघ्रातं पुष्पं किशलयमलूनं कररुहैः रनाविद्धं रत्नं मधु नवमनास्वादितरसम् अखण्डं पुण्यानां फलमिव च तद्रूपमनघं न जाने भोक्तारं कमिह समुपस्थास्यति विधि। अनेनैव प्रकृतिवर्णनस्य मानवीकरणं, मानवीयभावनानां तत्र सुन्दरं समन्वयं प्राप्यते। प्राकृतिक उपादानं मानवीयसौन्दर्यवर्णने उपकरणरूपेण तेन प्रस्तुतम् आचार्येण वा कवि कालिदासेन। अतः शकुन्तलायाः सहजसौन्दर्यस्य प्रस्फुटनं वशात् कवि प्राकृतिक उपकरणानाम् आश्रयं प्राप्नोति। यथा अधरः किसलय रागः कोमल विट्पानुकारिणो बाहु कुसुममिव लोभनीयं यौवनम् अंगेषु सन्नद्धम्। नंदस्य उपमालंकारे एकः उदाहरणम् अत्र एकं प्राप्यते। तम गौरवं बुद्धगतं चकर्ष भार्यानुराग पुनराचकर्ष सो अनिश्चयान्नापि ययो न तस्यो तरंगेष्वपि
विवराजहंस है। अनेन प्रकारेण शनै शनै कृत्रिम काव्यशैल्या विकास है अभवत्। कविनां पाण्डित्य प्रदर्शनस्य प्रवृत्ति प्रदर्शिता, अलंकार प्रयोगे प्रवीणता, शब्दाडंबरे एव केचन कवयः तु व्याकरण वैदुष्य प्रदर्शने एव संलग्नाः भवन्ति स्म। तत्र कालिदासस्य काव्यशैल्याः प्रभाविताः, परन्तु वैदुष्य व्यामोहेन स्थाने स्थाने तत्र वैदुष्यं प्राप्यते। अर्थस्य गांभीर्यं, साभिप्राय व्यंजना इत्यादि भारवी कवि भाषा वर्तते। स्वयमेव काव्यशैल्या वर्णनं तेन कृतं भारवी कविना। स्फुटता न पदैरपाकृता न च न स्वीकृतम् अर्थगौरवं, रचिता पृथगर्थता गिरां न च सामर्थ्यम् अपोहितं क्वचित्। वैदुष्य प्रदर्शनेन संपूर्ण श्लोके एकैव व्यंजन या प्रयोगम दृश्यते भारवी कवीर ग्रंथे। यथा न नो नन्नुन्नो नुन्नो नो नाना नाना नना ननु नुन्नो अनुन्नो ननुन्नेन्नो नानेना नुन्नुन्नुनन्। अनेने व्याकरण से प्राधान्येन काव्यगत सुंदरताया सरसताया वा अभाव है। अस्मिन् संदर्भे स्वयमेव उक्तं दीपतुल्ये प्रबंधोयम शब्द लक्षण चक्षुषां हस्तामर्श इवान्धानां भवेत व्याकरणाद्यते। अनेन प्रकारेण कथितम् उपमा कालिदासस्य भारवेरर्थ गौरवं दंडिनः पदलालित्यं माघे सन्ति त्रयोगुणा। अर्थात महाकवि माघस्य काव्ये संपूर्णत्वं प्राप्यते। त्रयोगुणाः उपमा अर्थगौरवं पदलालित्यं, त्रयोगुणा माघस्य काव्ये प्राप्यते। शिशुपालवधे इति। अनेनैव घंटामाघ इति उपाधिना विभूषितः माघ है। यथा उदयति विततोर्ध्वरश्मिरज्जा वहिमरुचौ हिमधाम्नि याति चास्तं वहति गिरिरयं विलंबि घंटाद्वय परिवारित वारणेन्द्रलीलाम्। अनेन प्रकारेण भारतीय समालोचकाः संस्कृत काव्य परंपरायां नेषधीय चरितमपि सर्वश्रेष्ठं मन्यन्ते। अतएव कथितं तावद्भा भारवे भाति यावन् माघस्य नोदयः उदिते नैषधे काव्ये क्व माघ क्व च भारवी। अनेन प्रकारेण नैषधीय चरितस्य कोमल कांत पदावली, सुंदर शब्द चयनम, भावभंगिमा, भाषा सौंदर्य, सरसत्वम, रमणीय रसधारा, संगीतमयी सुमधुर छंद योजना इति विद्वन्मंडली द्वारेण मुक्त कंठेन प्रशंसा कृता। नेषधे पदलालित्यम इति उक्तम। अनेन प्रकारेण नेषद महाकाव्यम संस्कृत साहित्ये प्रसिद्धम इति न संशय अलम।